हरिचनेमि स्वस्तिनोऽपि यत्पुत्र ददातु भद्रं कर्णेभिः सूर्यामदेवा भद्रं पश्येमाक्षतेग्राः श्रीरङ्गे तुष्टवागुं शस्तनोभिर्दशेमहि देवहितं जदायुः द्योः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वेदेवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधिगणानां मये पशु मम वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा विनायकं ब्रह्मेश्वरं सरस्वती प्रणम्यादौ सर्वकामार्थसिद्धये मङ्गलमूर्तये नमः श्रीमन्महागणाधिपतये नमः रमेश कार्य